ॐ नमः शिवाय। श्री शिव षडक्षरस्तोत्रम्। ओंकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामदं मोक्षवं चैव ओंकाराय नमो नमः। नयतं नवसम्भूतं नययाति पराद्भव। नानाशक्तिधरं देव नकाराय नमो नमः। महादेवं महात्मानं महाध्यानं परायणं। महापापहरं देव मकाराय नमो नमः। शिव शिव करं शान्तं लोकानां कीर्तिवर्धनं। शिवमेकपरं ब्रह्म शिकाराय नमो नमः। वाहनं वृषभयजं वासुकिकण्ठभूषणं। वामे शक्तिधरं देव वाकाराय नमो नमः। यत्र यत्र स्थितो देव्या योगज्ञयो महेश्वरं। यो गुरुं सर्वभूतानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं जपठेत् पठयेत् स्तुतिः। सर्वपापविशुद्धात्मा शिवलोके स गच्छति।